भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमः। सर्वेषां मंगलं भवतु, शुभं भूयात्। राघवेंद्र महोदय, अहं चित्राणि प्रेषितवती, स्थापयतु। तृतीया विभक्तेः चित्राणि, कारक उदाहरणानि प्रेषितवती। बालकः हस्तेन खादति, एतादृश चित्राणि प्रेषितवती। स्थापयतु। ह्यस्तनपाठः किमभवत्? अनुप्रतिग्विनश्च संप्रदानकारकमभवत्। अनन्तरम् अत्र सर्वे पश्यन्तु। पूर्वपाठः एतदेव पूर्वपाठ न, इतः पूर्वम्। अत्र पश्यन्तु सर्वे सम्यक् पश्यन्तु। अत्र बालक चित्राणि कानि कानि सन्ति वदन्तु। बालकः हस्तौ बालकः हस्तेन लिखति। न, अत्र बालकः हस्तेन लिखति। न, वाक्यम् अनन्तरम् अत्र चित्राणि पश्यन्तु वदन्तु। अत्र प्रथमचित्रे हस्तः लेखनक्रिया अस्ति। लेखनक्रियायाः साधनं किमस्ति? अत्र लेखनी अस्ति, परन्तु अत्र हस्तः दर्शितवन्तः एते। अतः साधनं किमस्ति? लेखनस्य साधनं हस्तः। लेखनस्य साधनं हस्तः। किं करोति क्रिया? लिखति। लेखनस्य क्रिया कः करोति? बालकः करोति। बालकस्य साधनं किमस्ति? लेखनी। अत्र चित्रे किमस्ति? तदेव हस्तः। अत्र लेखनस्य साधनं हस्तः। अतः साधनं किमस्ति? करणमस्ति। साधनं किमस्ति? करणं। साधनं करणं, साधकतमं करणम्। अन्य पश्यन्तु, अत्र कः अस्ति? चित्रकारः कूर्चः। चित्रकरः अत्र शुद्धमस्ति। चित्रकरः। अत्र किमस्ति? कूर्चः। किं करोति? चित्रकरः चित्रं निर्माति। चित्रनिर्माणसमये साधनं किमस्ति? कूर्चः। चित्रनिर्माणं कः करोति?
चित्रकरः चित्रकरः करोति अतः चित्रकरस्य साधनं कूर्चः चित्रकरस्य साधनं किमस्ति कूर्चः कूर्चः अतः कूर्चः किमस्ति चित्रकरस्य चित्रकरस्य करणमस्ति तद् कारकं किं भवति साधकतमं करणं करणं किमस्ति साधनमस्ति करणं किमस्ति साधनं यत् साधनमस्ति तत् करणं यत् साधनमस्ति तत् करणं चित्रकरस्य साधनमस्ति नास्ति कूर्चः अस्ति कूर्चः साधनमस्ति यत् साधनं तत् करणं यत् साधनं तत् किमस्ति करणं करणे किं भवति तृतीया कर्तृकरणयोः तृतीया विभक्ति भवति अतः चित्रकरः कूर्चेन चित्रं निर्माति कूर्चः कूर्चेन हस्तः हस्तेन कूर्चः कूर्चेन एतादृशः वदन्तु अन्य चित्रं पश्यन्तु वृद्धा दण्डः वृद्धायाः साधनं ताडनस्य क्रिया का करोति ताडनस्य क्रिया वृद्धा करोति तस्य साधनं किमस्ति दण्डः अस्ति दण्डः साधनम् इत्युक्ते करणमस्ति तस्याः करणम् अतः तत्र तृतीया वर्तते एतादृशं अग्रे गच्छतु महोदय चमसः दण्डः अग्रे चमसः अभवत् चमसः वदन्तु वाक्यनिर्माणं कुर्वन्तु बालकः चमसः बालकः चमसेन खादति किमर्थम् अत्र चमसः चमसेन अभवत् चमसः करणमस्ति साधनमस्ति साधनमस्ति साधनस्य करणसंज्ञा भवति यत् करणं तत् तृतीया विभक्ति यत् करणं तत् तृतीया विभक्ति भवति सम्यक् अवगतम् नावगतम् अग्रे गच्छामः अग्रे राघव महोदय अग्रे आकारान्त अस्ति साधनम् अग्रे अत्रापि दण्डः दण्डेन अनन्तरम् अत्र पश्यन्तु अग्रे अत्र कृषकः अत्र पश्यन्तु कृषकः इतः पूर्वम् अत्र पश्यन्तु कृषकः हलं कर्षति क्षेत्रे किं करोति कर्षकः कर्षति దున్నుచున్నాడు అక్కడ ఉన్న చూడండి कर्षण क्रिया कः करोति अतः कर्षति कृषकः तस्य साधनं किमस्ति हलम् इतः पूर्वं हस्तः हस्तेन हलं हलेन हलम् अकारान्त नपुंसकलिङ्गम् अस्ति हलं हलेन हस्तः हस्तेन अवगतं हलम् उपनेत्रं हलम् अवगतं न अवगतं कृषकः हलेन कर्षति अवगतम् अग्रे गच्छामः अत्र अकारान्त नपुंसकलिङ्गस्य किं रूपं भवति अकारान्त पुल्लिङ्ग किं रूपं भवति इति दर्शितवती अहम् अत्र पश्यन्तु आपणिकः अस्ति तुला अस्ति तोलयति क्रियां करोति एषः किं करोति तोलयति क्रिया कः करोति आपणिकः तस्य साधनं किमस्ति तुला
तुला तुला तुलया तुला तुलया सीता सीतया तुला तुलया आपणिकः तुलया तोलयति। इतः पूर्वं शब्दरूपाणि यदि जानन्ति तेषां कृते कठिनं नास्ति। तोलनक्रिया आपणिकः करोति, तस्य साधनं किमस्ति? तुला तुला कथमस्ति? शब्दस्य रूपं कथमस्ति? आकारान्त स्त्रीलिङ्गम्। आकारान्त स्त्रीलिङ्गमस्ति, अतः तुलया तुलया आपणिकः तुलया तोलयति। तुलया किमर्थम् अभवत्? तुलया किमर्थम् अभवत्? तृतीया विभक्ति किमर्थं तुलया किमर्थम् अभवत्? स्त्रीलिङ्गमस्ति, तत् करणं साधनमस्ति, अतः करणसंज्ञा अभवत्। अवगतम्? छुरिका छुरिकया। अग्रे गच्छामः राघव महोदय। कुञ्चिका कुञ्चिकया। अत्र कुञ्चिका साधनमस्ति। परिचारकः कुञ्चिकया तालम् उद्घाटयति। तालं तालकं किमपि वक्तुं शक्नुमः। कुञ्चिका कुञ्चिकया उद्घाटनस्य क्रिया कः करोति? उद्घाटनस्य क्रिया कः करोति? परिचारकः। तस्य साधनं किमस्ति? कुञ्चिका अस्ति। अतः साधनं किमस्ति? करणमस्ति, तस्य करणमस्ति, अतः तृतीया विभक्ति भूत्वा कुञ्चिका कुञ्चिकया अभवत्। अवगतम्? अग्रे गच्छामः। अग्रे स्थापयतु। अन्तिमं लेखनी। अत्र पश्यन्तु, अध्यापिका लेखनी अस्ति। अध्यापिकायाः साधनं किमस्ति? अत्र लेखनक्रिया क्रियायाः साधनं लेखनी अस्ति। लेखनी लेखन्या, नदी नद्या, लेखनी लेखन्या, सूची सूच्या। अत्र पश्यन्तु, अध्यापिका लेखन्या लिखति। लेखनस्य क्रिया का करोति? अध्यापिका। लिखति क्रिया अध्यापिका करोति। तस्य साधनं किमस्ति? लेखनी अस्ति, अतः लेखनी साधनमस्ति, करणसंज्ञां भूत्वा तृतीया विभक्ति अभवत्। लेखनी तृतीया एकवचनं किं भवति? लेखन्या। एतादृशं सर्वत्र जानन्तु। अग्रे गच्छामः। अवगतम्? सूची सूच्या निष्कासयतु महोदय। अधुना साधकतमं करणं सूत्रमस्ति, तत् स्थापयतु। साधकतमं करणं सूत्रमस्ति। पाणिनिमहर्षेः जीवनवृत्तान्तं पठन्तु। तत्र का विभक्ति अस्ति, क्रिया किमस्ति, लिखित्वा प्रेषयन्तु। साधकतमं करणम्। अत्र पश्यन्तु, साधकतमं करणं प्रथम अध्यायः चतुर्थपादः 24 सूत्रमस्ति। अत्र पदद्वयमस्ति। साधकतमं करणं सर्वे पश्यन्ति? अस्तु, साधकतमं करणम्। अत्र पदद्वयमस्ति। साधकतमं करणं मा अक्षरम् अधिकमस्ति पदविभजने, तत्र त्रुटि अस्ति। साधकतमं सम्यक् एव। साधकतमं सम्यक् एव, त्रुटि नास्ति, सम्यक् एव। साधकतमं प्रथमा एकवचनं करणं, प्रथमा एकवचनं। अनुवृत्ति किमस्ति? कारके। अनुवृत्ति किमस्ति? कारके अस्ति। बहु सुलभं, बहु सरलतया अवगन्तुं शक्नुवन्ति सर्वे। इतः पूर्वं
उदाहरणरूपेण सर्वे वाक्यनिर्माणं कृतवन्तः कृतवन्तः न कृतवन्तः वाक्यनिर्माणम् अभवत् अत्र पश्यन्तु दात्रेण लुनाति दात्री कोडवली दात्री इत्युक्ते कोडवली लुनाति कोयडं कोडवलितो कोस्ताडु दात्रेण लुनाति तत्र क्षेत्रे महिलाः सस्यं केन लुनाति महिला सस्यं केन लुनाति दात्रेण लुनाति कोडवलितो कोस्तुंदी दात्रेण इत्युक्ते कोडवली लुनाति कोयडं घासं दात्रेण लुनाति सस्यं सस्यं అంటే పంట घासं అంటే గడ్డి दात्रेण लुनाति महिला क्षेत्रे दात्रेण लुनाति अवगतं महिलायाः साधनं किमस्ति तत्र दात्रं वनं वनेन गृहं गृहेण दात्रेण लुनाति अत्र महिलायाः साधनं दात्रमस्ति लुनाति क्रिया कर्तुं दात्रं साधनमस्ति अतः दात्रेण साधनं करणं भवति करणे तृतीया विभक्ति भवति अतः दात्रेण लुनाति परुषुना छिनत्ति परुषुः गोडलि परुषुः किमस्ति गोडलि परशुरामः सर्वदा तत्र समीपे स्थापयति हस्ते स्थापयति परशु अतः परशुरामः सः यस्य हस्ते परशुः अस्ति सः परशुरामः अवगतं परशु छिनत्ति కొట్టడం గొడ్డలితో కొట్టడం నరకడం కట్టెలు కొట్టడం కట్టెలు నరకడం అంటాం కదా చినత్తి అంటే చినత్తి భినత్తి అంటే ముక్కలుగా భినత్తి అంటే ముక్కలుగా కోయడం చినత్తి అంటే నరకడం परशुना छिनत्ति लकड़ी काटता है परशुना परशु इत्युक्ते क्या गोड्डली गोड्डली तेलुगु भाषायां गोड्डली कुल्हाड़ी हिंदी भाषायां अत्र एक माता अस्ति सा हिंदी भाषा एव जानाति अतः तस्याः कृते मध्ये मध्ये हिंदी अपि वक्तव्यं मया परशु इत्युक्ते कुल्हाड़ी गोड्डली छिनत्ति काटना అంటే కట్టెలు కొట్టడం అంటాం మనం తెలుగులో నరకడం మనము తెలుగులో కొన్ని శబ్దాలు ఎట్లంటే పరిమితం ఉంటే కొన్ని హిందీలో పరిమితం మనం చెరుకు తిన్నాము అంటాం చెరుకుని ఏమంటాం తింటాం చెరుకు తింటాము అదే హిందీలో వచ్చేసరికి గన్నే చూస్తే హై నై खाते माने चबा के खाते हैं लेकिन उसका रस చూస్తే हैं చూసిన అంటే ఆ రసాన్ని ఆస్వాదిస్తాం కాబట్టి వాళ్ళు ఏమంటారంటే గన్నా చూసిన మనం ఏమంటాం చెరుకు తింటున్నాం కదా చెరుకు తింటున్నాం అంటామా చెరుకు తింటున్నాం అదే హిందీకి వచ్చేసరికి గన్నా చూసిన అక్కడ ఎవరి సందర్భం వాళ్ళు నీళ్లు పక్కడనా అంటే గలత్ చూసిన రసాన్ని ఆస్వాదిస్తాం దాంట్లో ఉన్న రసాన్ని ఆస్వాదిస్తాం అక్కడ ఒకసారి శిబిరంలో వాళ్ళు ఏమన్నారు గన్నే ఖాతే హే అని అడిగిండ్రట అక్కడ వాళ్ళని ఉత్తర భారతం వాళ్ళు పగలబడి నవ్విరు గన్న ఖానా మానే సంపూర్ణ ఖానా ఉస్కో चबा के खा के पेट में लेके जाना కాబట్టి వాళ్ళకి అది కాస్త హాస్యాస్పదంగా మనకు అది మామూలే కేవలం మధ్యలో మీకు వినోదం కొరకు చెప్పాను దాత్రేణ లునాతి పరుషునా छिनत्ति అత్ర దాత్రం సాధనమస్తి పరుషుః సాధనమస్తి అతః సాధనం किं भवति करणं भवति यत्र करणं भवति तत्र किं भवति
चतुर्थी तृतीया विभक्ति तृतीया विभक्ति विभक्ति। Sorry, भवति तृतीया। साधकतमं तत् कारकं करणकारकं भवति सम्यक् अवगतं शङ्का अस्ति पुष्पा भगिनी नास्ति अस्तु अग्रे गच्छामः दिवः कर्म च अग्रे दिवः कर्म च दिवः कर्म च प्रथमपादः प्रथम अध्यायः चतुर्थपादः त्रयश्चत्वारिंशत् सूत्रमस्ति अत्र पदत्रयं कति पदानि सन्ति दिवः कर्म च दिवः दिव धातु अस्ति दिवः दिवः षष्ठी एकवचनं कर्म प्रथमा एकवचनं च अव्ययपदम् अत्र अर्थात् पूर्वम् उदाहरणं पश्यन्तु अक्षान् दीव्यति अक्षान् अक्षः అంటే పాచికలు ఒకప్పుడు మహాభారత కాలంలో కూడా ఆడేవాళ్ళు కదా పాచికలు ఆడేవాళ్ళు కదా అక్షాన్ అంటే పాచికలు అక్షః అక్షాన్ దీవ్యతి అక్షైర్ దీవ్యతి రెండు వచ్చాయి చకారం అంటే మరియు చ అంటే మరియు కదా అంటే పైన ఉన్న కరణకారకము తర్వాత కర్మకారకంలో కూడా ఈ శబ్దాలను వాడతారు అక్షధాతోః ప్రయోగే యత్ సాధనమస్తి అక్షధాతున దివధాతు దీవ్యతి माताजी यत्र दिवः प्रथमा विभक्ति अस्ति दिवः षष्ठी एकवचनं षष्ठी दिव हलन्त शब्दः दिव वाक् वाचः दिवः हलन्त शब्दः अस्ति दिवः अकारान्त पुल्लिङ्गं नास्ति दिवः अकारान्त पुल्लिङ्गं नास्ति दिव वकारान्त हलन्त शब्दः अस्ति वकारान्त पुल्लिङ्ग इतः पूर्वम् अहम् उक्तवती धातोः प्रयोगे क्रिया अपि भवति कर्ता निर्माणमपि कर्तुं शक्नुमः अत्र दिवः षष्ठी पदमस्ति इत्युक्ते दिव धातु दिवः